यावदेतान्निरीक्षेऽहं योद्धुकामान्नवस्थितान् केर्मया सह योद्धव्यामस्मिन् रणसमुद्यमे योत्स्यमानानविक्षेहं य एतेऽत्र समागताः धार्तराष्ट्रस्य दुर्बुद्धेर्युद्धे प्रियचिकीर्षवः सञ्जय उवाच एवमुक्तो ऋषिकेशो गुडाकेशेन भारतसेनयोरुभयोर्मध्ये स्थापयित्वा रथोत्तमम् भीष्मद्रोणप्रमुखतः च महिक्षिताम् उवाच पार्थ पश्यैतान् समवेतान् कुरून्निति तत्रा पश्यस्ति तान् पार्थः आचार्यान पितामहान् आचार्यान्मातुलान् भ्रातृन् पुत्रान् पौत्रान् सखींस्तथां श्वशुरान् सुरीदश्चैव सेनयोरुभयोरपि तान् समीक्ष्यस्य कौन्तेयस्य सर्वान् बन्धूनवस्थितान् कृपया परया विष्टो विषेदन्निदमब्रवीत् अर्जुन उवाच दृष्ट्वेवं स्वजनं कृष्ण युयुत्सुं समुपस्थितं सीदन्ती मम गात्राणि मुखं च परिशुष्यति वेपथुश्च शरीरे मे रोमहर्षश्च जायते गाण्डीवं संसते हत्वा त्वक्चैव परिदह्यते न च शक्नोम्यवस्थातुं भ्रामतीवच मे मनः निमित्तानि च पश्यामि विपरीतानि केशवा न च स्वजनमाहवे न काङ्क्षे विजयं कृष्ण न च राज्यं सुखानि च किं नो राजेन गोविन्द किं भोगैर्जीवितेन वा आचार्याः पितरस् पितरः पुत्रास् तथैव च पितामहाः मातुलाः श्वसुराः सम्बन्धिनस्तथा एतान् हन्तुमिच्छामि घ्नतोपि मधुसूदन अपि त्रैलोक्यराज्यस्य हेतोः किं कृते निहत्य धार्तराष्ट्रान्नः काप्रीति स्यात् पापमेवाश्रये तस्मान् हत्वेतानाततायिनः तस्मान्नार्हा वयं हन्तुं दार्तराष्ट्रान् स्वबान्धवान् स्वजन हि कथम हवा सुखी न्याम माधव